श्रीगुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। ओंकारपुरुलां जगज्जननी निन्पादं स्मरिच्चन्वहं शङ्काहीनमुरच्चिडां सविनयं सत्यं परं धीमहि। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। हरे राम। किष्किन्धाकाण्डं सर्गं 39। इति ब्रुवाणं सुग्रीवं रामो धर्मभृतां वरः बाहुभ्यां सम्परिष्वज्य प्रत्युवाच कृताञ्जलिं। यदिन्द्रो वर्षते वर्षं न तच्चित्रं भविष्यति आदित्योऽसौ सहस्रांशु कुर्याद्विधिविरं नभः चन्द्रमा रजनीं कुर्यात् प्रभया सौम्य निर्मलां त्वद्विधो वापि मित्राणां प्रीतिं कुर्यात् परं तप। एवं त्वयि न तच्चित्रं भवेत्यत् सौम्यशोभनं जानाम्यहं त्वां सुग्रीव सततं प्रियवादिनं त्वत्सनाथः सखे सङ्ख्ये जेतास्मि सकला नरीन् त्वमेव मे सुहृन्मित्रं साहाय्यं कर्तुमर्हसि। जहारात्मविनाशाय मैथिलीं राक्षसाधमः वञ्चयित्वा तु पौलोमी मनुह्लादो यथा शचीं न चिरात्तं वदिष्यामि रावणं निशितैश्वरैः पौलोम्या पितरं नृप्तं शतक्रतुरिवारिः। एतस्मिन्नन्तरे चैव रजसमभिवर्तत उष्णतीव्रां सहस्रांशोच्छादयद् गगने प्रभां दिशः पैत्याकुलाश्चासं तमसा तेन दूषिताः चचाल च मही सर्वा सशैलवनकानना। ततो नगेन्द्रसंकाशैस्तीक्ष्णं दंष्ट्रैर्महाबलैः कृत्स्ना संच्छादिता भूमिरसङ्ख्येयै प्लवङ्गमैः निमेषान्तरमात्रेण ततस्तैर्हरियूथपैः कोटिशतपरिवारैर्वानरैर्हरियूथपैः नादेयै पार्वतेयैश्च सामुद्रैश्च महाबलैः हरिभिर्मेघनिर्हादैः अन्यैश्च वनवासिभिः तरुणादित्यवर्णैश्च शशिगौरैश्च वानरैः पद्मकेसरवर्णैश्च श्वेतैर्हेमकृतालयैः कोटिसहस्रैर्दशभिः श्रीमान् परिवृतस्तदा वीरशतबलिर्नाम वानरप्रत्यदृश्यत। ततः काञ्चनशैलाभस्ताराया वीर्यवान् पिता अनेकैर्बहुसाहस्रैः कोटिभिः प्रत्यदृश्यत। तथा परेण कोटीनां सहस्रेण समन्वितः पिता रुमाया सम्प्राप्तः सुग्रीवश्च शुरो विभुः पद्मकेसरसङ्काश तरुणार्कनिभानन बुद्धिमान् वानरश्रेष्ठः सर्ववानरसत्तमः अनेकैर्बहुशास्त्री वानराणां समन्वितः पिता हनुमतः श्रीमान् केसरी प्रत्यदृश्यत। गोलाङ्गूलमहाराजो गवाक्षो भीमविक्रमः वृतः कोटिसहस्रेण वानराणामदृश्यत। वृक्षाणां भीमवेगानां धूम्रशत्रुनिबर्हण वृतः कोटिसहस्राभ्यां द्वाभ्यां समभिवर्तत। महाचलनिभैर्घोरैः पनसो नाम यूथपः आजगाम महावीर्यस्तिसृभिः कोटिभिर्वृतः
नीलाञ्जनचयाकारो नीलो नामेष यूथपः अदृश्यत महाकायः कोटिभिर्दशभिर्वृतः ततः काञ्चनशैलाभो गवयो नाम यूथपः आजगाम महावीर्यः कोटिभिः पञ्चभिर्वृतः दरीमुखश्च बलवान् यूथपोऽभ्याययौ तदा वृतः कोटिसहस्रेण सुग्रीवं समवस्थितः मैन्दश्च द्विविधश्चोभावश्चिपुत्रौ महाबलौ कोटिकोटिसहस्रेण वानराणामदृश्यतां गजश्च बलवान् वीरस्तिसृभिः कोटिभिर्वृतः आजगाम महातेजा सुग्रीवस्य समीपतः ऋक्षराजो महातेजा जाम्बवान् नामतः कोटिभिर्दशाभिर्व्याप्तः सुग्रीवस्य वशे स्थितः रुमणो नाम तेजस्वी विक्रान्तेर्वानरैर्वृतः आगतो बलवांस्तूर्णं कोटिशतसमावृतः ततः कोटिसहस्राणां सहस्रेण शतेन च पृष्ठतोऽनुगतः प्राप्तो हरिभिर्गन्धमादनः ततः पद्मसहस्रेण वृतः शङ्कुशतेन च युवराजोऽङ्गदः प्राप्तः पितुस्तुल्यपराक्रमः ततस्ताराद्युतिस्तारो हरिभिर्भीमविक्रमैः पञ्चभिर्हरिकोटिभिर्दूरतः पर्यदृश्यत इन्द्रजानुकविर्वीरो यूथपः प्रत्यदृश्यत एकादशानां कोटीनाम् ईश्वरस्तेश्च संवृतः ततोरम्भस्त्वनुप्राप्तः तरुणादित्यसन्निभः अयुतेन वृतश्चैव सहस्रेण शतेन च ततो यूथपतिर्वीरो दुर्मुखो नाम वानरः प्रत्यदृश्यत कोटिभ्यां द्वाभ्यां परिवृतो बली कैलासशिखराकारैर्वानरैर्भीमविक्रमैः पृथक् कोटिसहस्रेण हनुमान् प्रत्यदृश्यत नलश्चापि महावीर्यः संवृतो द्रुमवासिभिः कोटिशतेन सम्प्राप्तः सहस्रेण शतेन च ततो दधिमुखः श्रीमान् कोटिभिर्दशभिर्वृतः सम्प्राप्तोऽभिनदंस्तस्य सुग्रीवस्य महात्मनः शरभः कुमुदो वह्निर्वानरो रम्ह एव च एते चान्ये च बहवो वानराः कामरूपिणः आवृत्य पृथिवीं सर्वां पर्वतांश्च वनानि च यूथपा समनुप्राप्ता येषां संख्या न विद्यते आगताश्च निविष्टाश्च पृथिव्यां सर्ववानराः आप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः अभ्यवर्तन्त सुग्रीवं सूर्यमभ्रगणा इव कुर्वाणा बहुशब्दांश्च प्रकृष्टा बाहुशालिनः शिरोभिर्वानरेन्द्राय सुग्रीवाय न्यवेदयन् अपरे वानरश्रेष्ठा संगम्य च यथोचितं सुग्रीवेण समागम्य स्थिता प्राञ्जलयस्तदा सुग्रीवस्त्वरितो रामे सर्वांस्तान् वानरर्षभान् निवेदयित्वा धर्मज्ञ स्थितः प्राञ्जलिरब्रवीत् यथा सुखं पर्वतनिर्झरेषु वनेषु सर्वेषु च वानरेन्द्राः निवेशयित्वा विधिवद्बलानि बलं बलज्ञः प्रतिपत्तुमीष्टे हरे राम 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 हरे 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 राम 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 हरे हरे।